ह्रीङ्कारासनगर्भिता नरशिखा सौः क्लीं कलां बिभ्रतीं सौवर्णाम्बरधारिणीं वरसुधाधौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां स्रग्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकणां श्रीचक्रसञ्चारिणीम् अस्य श्रीशुद्धशक्तिमाला महामन्त्रस्य उपस्थेन्द्रियाधिष्ठायी वरुणादित्य ऋषिः दैवी गायत्री छन्दः सात्विक ककार भट्टारकपीठस्थित कामेश्वराङ्कनिलय महाकामेश्वरी श्रीललिता भट्टारिका देवता ऐं बीजम् क्लीं शक्तिः सौः कीलकम् मम खड्गसिद्ध्यर्थे सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् तादृशं खड्गमाप्नोति येन हस्तस्थितेन वै अष्टादश महाद्वीपसम्राट् भोक्ता भविष्यति आरक्ताभां त्रिनेत्रामरुणिमवसनां रत्नताटङ्करम्यां हस्तां भोजैः सपाशाङ्कुशमदनधनुस्सायकैर्विस्फुरन्तीम् आपीनोत्तुङ्गवक्षोरुहकलशलुठत्तारहारोज्ज्वलाङ्गी ध्यायेदम्भोरुहस्थामरुणिमवसनामीश्वरीमीश्वराणाम् ॐ